अथ महाभारतान्तर्गतम् श्रीशिवसहस्रनामस्तोत्रम् ध्यानम् वन्दे देवमुमापतिम् सुरगुरुम् वन्दे जगत्कारणम् वन्दे पण्णगभूषणम् मृगधरम् वन्दे पशूनां पतिम् वन्दे सूर्यशशाङ्कवन्निनयनम् वन्दे मुकुन्दप्रियम् वन्दे भक्तजनाश्रयञ्च वरदम् वन्दे शिवम् शङ्करम् भुर्भीम प्रवरो वरदो वरक सर्वात्मा सर्वा विख्याको सर्वा सर्वा झटी चर्मी शिखंडी सर्वांगनक सर्वा हरश्चरी नाक्ष सर्वूतहर प्रभु प्रवृत्तिवृत्तिशाश्वत तो ध्रुवक शमशान भगवान कचरो गोचरोदनक अभिवाद्यो महाकर्मा तपस्वी ावनक उन्मत्तवेषप्रच्छन्नक सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशा महात्मा सर्वभूतात्मा विश्वरूपो महाकनुको लोकपालोन्तर्हितात्मा प्रसादो हयगर्दभिः पवित्रं च महांश्चैव नियमो नियमाश्रितक सर्वकर्मा स्वयम्भूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्षो ोमो नक्षत्रसाधक चन्द्र सूर्य क्षणिकेतुर्ग्रहो ग्रहपतिर्वरक अत्रिरत्य नमस्कर्ता मृगबाणार्पणो नग महातप घोरतप अदीनो दीनसाधक क संवत्सरकरोमन्त्रक प्रमाणं परमं तपः योगी योज्यो मखाबीजो मकारेता महाबलक सुवर्णरेता सर्वज्ञक सुबीजो बीजवाकनख दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूप स्वयं श्रेष्ठो बलवीरो बलो गणक गनका। गणकर्ता गणपतिर्दिग्वासा कामयेव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरख कमण्डलुधरो दन्वि बाणकस्तकपालवान् अशनीशतग्निख्गी च पट्टिषी चायुधि महान् स्रुवहस्तस्सुरूपश्च तेजस्तेजस्करोनिधिकि उष्णीषी च सुवक्त्रश्च उदग्रोविनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थकृष्ण एव च शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्गर्ध्वशायी नभस्तलक त्रिजटी चिरवासाश्च रुद्रसेनापतिर्विभुको अखश्चरो नक्तञ्चरस्तिग्मन्युस्सुवर्चसख गजकादैत्यकालो लोकदाता गुणाकरक सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतक कालयोगीमकाणादक सर्वकामश्चतुष्पथक् निशाचरः भूतचारी महेश्वरः बहुभूतो बहुधर स्वर्वानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपाःपाशो नित्यो गिरिरुहोणभः सखस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः अदर्शनो दर्शनात्मा यज्ञका कामनाशकः दक्षयागापहारी च सुसखो मध्यमस्तता तेजोपहारी बलकामुदितो जितो वरख गम्भीर गोष गम्भीरो गम्भीर बलवाकनक न्यग्रोदरूपो न्यग्रोदो वृक्षपर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो मखाननख विश्वक्सेनो हरिर्यज्ञक संयुगापीडवाकनक तीक्ष्णतापश्च हर्यश्वख सखायः कर्मकालवित् विष्णुप्रसादितो यज्ञक समुद्रो बडवामुखक हुताशण सखायश्च प्रशान्तात्मा हुताशनख उग्रतेजा मखातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिकिमुण्डीजटीज्वालि मूर्तिजोमूर्धगोबली वेणवीपणवीतालि खलिकालकटङ्कटक नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनस्तु शरणो किरण्यकवचोद्भवक मेढ्रजो बलचारी च महीचारी श्रुतस्तता सर्वतूर्यनिनादी च सर्वातोद्यपरिग्रहक व्यालरूपो गुकावासी गुको मालीतरङ्गवित् त्रिदशस्त्रिकालदृक्कर्म सर्वबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणां युधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासा सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित् सर्ववास सर्वचारी दुर्वासावासवोमरक हैमोके मकरो यज्ञक सर्वधारी धरोत्तमक लोकिताक्षोमकाक्षश्च विजयाक्षो विशारदक सङ्ग्रहो निग्रहः कर्ता सर्पचीरनिवासनख मुख्यो मुख्यश्च देखश्च काकलिस्सर्वकामदख सर्वकालप्रसादश्च सुबलो बलरूपधृत सर्वकामवरश्चैव सर्वद सर्वतोमुख आकाशनिर्विरूपश्च निपाति ह्यवशः कगख रौद्ररूपों शुरादित्यो बहु रश्मिस्तुवर्चसे वसुवेगो मखावेगो मनोवेगो निशाचरक सर्ववासी श्रियावासी उपदेशकरो करक मुनिरात्मनिरालोकक सम्भग्नश्च सहस्रदक पक्षी च पक्षरूपश्च अतिदीप्तो विशां उन्मादो मदनः कामो ह्यश्वत्तोर्तकरो यशक वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनक योगी महर्षिश्च सिद्धात्सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययक महासेनो विशाखश्च षष्टिभागो गवां पतिः वज्रहस्तश्च विष्कम्बी चमूस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनक वाचस्पत्यो वाजसनो नित्यमाश्रमपूजित ब्रह्मचारी लोकचारी सर्वचारी विचारविते निशाणैश्वरः कालो निशाचारी पिनाकवान् च नन्दिकरो हरिकि नन्दीश्वरश्च नन्दी च नन्दनो नगहारि निकन्ता च कालो ब्रह्मापितामखक चतुर्मुको मकालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षसुराध्यक्षो योगाध्यक्षो युगावगः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलक इति कल्पश्च गौतमोतनिशाकरकदम्बो ह्यदम्बो वैदम्बो वश्यो वशकरः कलिके लोककर्ता पशुपतिर्मखाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवच्चक्रेव च शुद्धात्मा शुद्धो मान्यो गतागतख बहुप्रसाद सुस्वप्नो दर्पणो तत्त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान्समरमर्दनः महामेघनिवासी च मखाघोरो वशीकरः अग्निर्ज्वालो महाज्वालो अतिधूम्रोहुतो हविः वृषणशङ्करो नित्यं वर्चस्वी धूमकेतनक नीलस्तताङ्गलुब्धश्च शोभनो निरवग्रहः दस्वस्ति भावश्च भागी भागकरो लघु उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णस्सु वर्णश्च इन्द्रियं सर्वदेहिनां मखापादो मकाकस्तो मकायो मखायशाख मखामुद मखामात्रो मखा नेत्रो निशालयक मखान्तको मखाकर्णो मकोष्टश्च मखाकणुकु मखानासो मखाकम्बुन्मखाग्रीवश्मशाणवाक मखावक्ष मखोरस्को ह्यन्तरात्मा मृगालयक लम्बनो लम्बितोष्टश्च मखा पयोनिधि ि मखादन्तो मखादंश्रो मखाजिपो मखामुख मखानको मखारोम मखाकेशो मखाजटख प्रसन्नश्च प्रसादश्च प्रत्ययोगिरिसादनख स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरणलो वायुवा कनक गण्डली मेरुदामा च देवाधिपतिरेव च अथर्वशेषामिते क्षणक यजुःपादभुजोगुह्यक प्रकाशो जङ्गमस्तथा अमोघार्तप्रसादश्च अभिगम्य सुदर्शनक उपकारप्रियसर्वख कनकः काञ्चनच्चविः नाभिर्नन्दिकरो भावख पुष्करस्तपतिस्थिरः द्वादशस्त्रा नश्चाद्यो यज्ञो यज्ञसमाहितक नक्तं कलिश्च कालश्च मकरः कालपूजितः सगनो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगुप्ता भस्मभूतस्तरुर्गणक लोकपालस्तथालूको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लसम्पन्नः शुचिर्भूतनिषेवितक आश्रमस्तक्रियावस्थो विश्वकर्म मतिर्वरः विशालशाखस्ताम्रोष्टोऽलस्सुनिश्चलक कपिलः कपिशुक्ल शुक्ल परोपरः गन्धर्वो ह्यदितिस्ताक्षः सुविज्ञेयः सु शारदक परश्वदायुधो देव अनुकारी सुबान्धवः तुम्बवीनो महाक्रोध ऊर्ध्वरीता जलेशयक उग्रो वशङ्करो वंशो वंशनादोह्यनिन्दितः सर्वाङ्गरूपो मायावीसुहृदोह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनकज्ञारिस्स कामारिर्मखादं श्रो मखायुधक मखा बहुधा निन्दितशर्वख शङ्कर शङ्करोदनक अमरेशो महादेवो विश्वदेवः सुरारिका अखिर्बुद्ध्यो निलाभश्च चेकितानोकविस्तथा अजैकपा च कापाली का त्रिशङ्कुरजितः शिवः धन्वन्तरि धूमकेतुस्कन्दो वैश्रवणस्तता दाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोदरः प्रभावः सर्वगोवायुरर्यमासवितारविः पुशङ्गुश्च विदाता च मान्दाता भूतभावनख विभुर्वर्णविभावी च सर्वकामगुणावकः पद्मनाभो महागर्भश्चन्द्रवक्त्रोऽनिलो नलख बलवांशोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरु कर्ता कुरु वासी कुरु भूतो गुणौषधः सर्वाशयो दर्पचारी सर्वेषाम् प्राणिनाम् पतिः देवदेवः सुखासक्तः सदसत् कैलासगिरिवासी च हिमवद्गिरिसंश्रयक कूलहारी कूलकर्ता बहुविद्यो वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्चदख सारग्रीवो महाजत्रुरलोलश्च महौषध सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः सिंहनादसिंह दंश सिंहगत सिंहवाहनक प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारङ्गो नव चक्राङ्ग केतुमालीसभावनख भूतालयोरहोरात्रन्दितः भूता वाकिता सर्वभूता विभुर्बवक अमोघसं यतो ह्यश्वो भोजनप्राणधारणः धृतिमान्मतिमान् दक्षः सत्कृतश्च युगाधिपक गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहापालप्रवेशिना क्रिष्टारीर मखाखर्षो जिता कामो जितेन्द्रियख है गांधारश्च सुवासश्च तपस सक्तो रतिन नरख है मखागीतो मखानृत्यो क्याप्सरोगणसेवितख है मखाकेतोर मखादातोर नैकत्सानुचरश्चलख है संयोगो आदेशः वृद्धो अतिवृद्धो है तोरनस्तारनोवा नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणक आषाढश्च सुशाण्डश्च ध्रुवोत हरिणोहरक वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापथ शिरोकारी विमर्शश्च सर्वलक्षणलक्षितक अक्षश्चरथयोगी च सर्वयोगी महाबलक समाम्नायो समाम्नायस्तीर्थदेवो मकारथक निर्जीवो जीवनो मन्त्रक शुभाक्षो बहुकर्षक रत्नप्रभूतो रत्नाङ्गो मखानवनिपानवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपो निधिः आरोहणोदिरोगश्च शीलधारी महायशाख सेनाकल्पो मखाकल्पो योगो युगकरो हरिः युगरूपो मकारूपो महानागहनो वध न्यायनिर्वपनःपादख पण्डितोख्यचलोपमख बहुमालो मखामालख शशिखरसुलोचनः विस्तारो कूपस्त्रियुग सपलोदयख त्रिलोचनो विषण्दो जटादरकः बिन्दुर्विसर्गस्तुमुखः शरः सर्वायुधः निवेदन सुखाजातकः सुगन्धारो मखादनुकु गन्धपाली च भगवानुत्थान सर्वकर्मणा मन्तानो बहुलो वायुः सकलः लस्तालः करस्ताली ऊर्ध्व छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयः क्रमक मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षकुभो वज्रो क्षतजिह्वसहस्रपात् सहस्रमुदेवेन्द्रक सर्वदेवमयो गुरुः सहस्रबाकुः सर्वाङ्गः शरण्यः सर्वलोककृत पवित्रम् त्रिकुण्मन्त्रः कनिष्ठकृष्णपिङ्गळः ब्रह्मदण्डविनिर्माता शतग्निपाशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजास्वयम्भुवक

मुखस्त्रैक्षो धर्मसाधारणो वरक चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्शेर्वसुरादित्यो विवस्वान्सवितामृतक व्यासर्गस्तु संक्षेपो विस्तारः पर्ययो नरक ऋतुसंवत्सरोमासः पक्षसङ्ख्या समापणः कलाकाष्ठा मुकूर्ताः क्षपाक्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्य Nuestro nerga सदसद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं निर्वाणं क्लादनश्चैव ब्रह्मलोकः परा गतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतक देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवा देवो देवर्षिर्देवासुरवरप्रदक देवासुरेश्वरो विश्वो देवासुरमखेश्वरक सर्वदेवमयो चिन्त्यो देवतात्मात्मसंभवक उद्भितृविक्रमो वैद्यो विरजो नीरजो मरक ईड्यो हस्तीश्वरो व्याघ्रो देव सिंहोणरशभ विबुदोग्रवरसूक्ष्मक सर्वदेवस्तपोमयक सुयुक्तश्रोभणो वज्रीप्रासानां प्रभवो व्ययक गुह कान्तो निजः सर्गः पवित्रम् सर्वपावनक शृङ्गिशृङ्गप्रियो श्रिंग बभ्रु राजराजो निरामय अभिरामःरगणो विरामः सर्वसाधनक ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसख स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनक सिद्धार्थ सिद्धभूतात्तो चिन्त्य सत्यव्रतशुचिः व्रताधिपः परम् ब्रह्मभक्तानां परमागतिः विमुक्तो मुक्त तेजश्च श्रीमान् श्रीवर्दनो जगत् इति श्रीमहाभारतान्तर्गतम् श्रीशिवसहस्रनामस्तोत्रम् सम्पूर्णम् करचरण कृतम् वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधम् विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धि जय जय करुणाब्दे श्रीमहादेव शम्भो श्रीमहादेव शम्भो